प्यारे भक्तों, आज बुधवार का दिन विघ्न विनाशक भगवान गणेश जी का दिन है। आज का दिन भगवान गणेश जी की पूजा अर्चना करने का सबसे उत्तम दिन माना जाता है। प्यारे भक्तों, आज हम आपको भगवान गणेश जी का गुप्त चमत्कारी मंत्र बताने वाले हैं। यह मंत्र भगवान गणेश जी का सबसे शक्तिशाली मंत्र माना जाता है। हमारे धर्म ग्रंथों में वर्णित है कि बुधवार के दिन भगवान गणेश जी के इस गुप्त मंत्र का जो भी भक्त सच्चे मन से जाप या श्रवण करता है, उसके सभी दुख कष्ट दूर हो जाते हैं। भगवान गणेश जी की कृपा से उसके सभी मनोरथ बहुत जल्दी पूर्ण होते हैं। इसलिए इस गुप्त मंत्र को सर्व मनोकामना पूर्ति मंत्र भी कहा जाता है। ऐसी मान्यता है कि आपके मन में जो भी कामना हो, उसे आप मंत्र जाप या श्रवण करने से पहले मन ही मन में भगवान गणेश जी से मांगकर मंत्र का 108 बार जाप या श्रवण करें। आपकी मनोकामना बहुत जल्दी पूरी होगी। प्यारे भक्तों, आइए भगवान गणेश जी के इस सर्व मनोकामना पूर्ति मंत्र को कम से कम 108 बार सुन लेते हैं। लेकिन उससे पहले सभी भक्तों से एक प्यारा सा निवेदन है। वीडियो पसंद आए तो दिल से एक लाइक करिएगा और इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र की विद्या को सब्सक्राइब करके कमेंट में जय गजानन महाराज जरूर लिखें। प्यारे भक्तों, सर्व मनोकामना पूर्ति मंत्र कुछ इस प्रकार है। विदेह रूपम भवबंधहारम सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेय सांख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्
अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन
चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः। विदेहरूपं भवबन्धहारं
सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः
विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः
विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं
भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलच्छमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्
अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशम् गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्
अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन चलत्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम्
अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः विदेहरूपं भवबन्धहारं सदा स्वनिष्ठं स्वसुखप्रदं तम् अमेयसाङ्ख्येन च लक्ष्यमीशं गजाननं भक्तियुक्तं भजामः।